గోవింద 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 గోవింద. द्वादशाः इति द्वादश अहः तां विच्छिन्द्युः छिन्द्युर्यत् यन्मध्ये अतिरात्रं कुर्युः अतिरात्रमित्यतिरात्रं कुर्युरुपदासुका उपदासुका गृहपतेः उपदासुकेत्युपदासुका गृहपतेर्वाक् गृहपतेरिति गृहपतेः वाक् स्यात् स्यादुपरिष्टात् उपरिष्टात् छन्दोमानां महाव्रतं छन्दोमानामिति छन्दः मानाः महाव्रतं कुर्वन्ति महाव्रतमिति महाव्रतं कुर्वन्ति सन्ततामेव सन्ततामिति सन्तताम् एव वाचमव अवरुन्धते रुन्धतेऽनुपदासुका अनुपदासुका गृहपतेः अनुपदासुकेत्यनुपदासुका गृहपतेर्वाक् गृहपतेरिति गृहपतेः वाक्परिष्टात् उपरिष्टात् छन्दोमानां महाव्रतं छन्दोमानामिति छन्दः मानां महाव्रतं कुर्वन्ति महाव्रतमिति महाव्रतं कुर्वन्ति सन्ततामेव सन्ततामिति सन्तताम् एव वाचमव अवरुन्धते रुन्धतेऽनुपदासुका अनुपदासुका गृहपतेः अनुपदासुकेत्यनुपदासुका गृहपतेर्वाक् गृहपतेरिति गृहपतेः वाग्भवति पशवः पशवो वै छन्दोमाः छन्दोमा अन्नम् छन्दोमा इति छन्दः माः अन्नं महाव्रतं यत् महाव्रतमिति महाव्रतं यदुपरिष्टात् छन्दोमानां महाव्रतं छन्दोमानामिति छन्दः मानां महाव्रतं कुर्वन्ति महाव्रतमिति महाव्रतं कुर्वन्ति पशुषु चैव अन्नाद्ये च अन्नाद्येत्यन्नाद्ये च तिष्ठन्ति आदित्या अकामयन्तोभयोरुद्धृयामेति इति ते एतं चतुर्दशरात्रमपश्यन् चतुर्दशरात्रमिति चतुर्दशरात्रम् अपश्यन्तम् तमा आहरन्तेन
अयजन्त अयजन्त ततः ततो वै ते त अस्मिग्श्च चामुष्मिन् अमुष्मिग्श्च स ये य एवं चतुर्दशरात्रमासते चतुर्दशरात्रमिति चतुर्दशरात्रम् आसत उभयोरेव लोकयोर्ध्रुवन्ति अस्मिग्श्च चामुष्मिन् अमुष्मिग्श्च चतुर्दशरात्रो भवति चतुर्दशरात्र इति चतुर्दशरात्रः भवति ग्राम्या ओषधयः आरण्या अवरुद्ध्या इत्यवरुद्ध्यैः यत्पराचीनानि पृष्ठानि भवन्त्यमुमेव तैर्लोकमभिजयन्ति यत्प्रतीचीनानि पृष्ठानि भवन्तीममेव तैर्लोकमभिजयन्ति त्रयस्त्रिगुंशौ मध्यतः त्रयस्त्रिगुंशाविधि त्रिगुंशौ मध्यतस्तोमौ भवतः साम्राज्यमेव साम्राज्यमिति साम्राज्यम् एव गच्छन्ति अधिराजौ भवतः अधिराजावित्यधिराजौ अधिराजा एव अधिराजा इत्यधिराजाः एव समानानां भवन्ति रात्रौ अधिरात्रावभितः अधिरात्रावित्यधिरात्रौ अभितो भवतः परिगृहीत्या इति परिगृहीत्यै प्रजापतिः प्रजापतिरिति प्रजापतिः सुवर्गमिति सुवहागम् लोकमयीते ऐत्रम् तम् देवा अन्वायन् आयन्तान् तानादित्याश्च पशवश्च चानो अन्वायन् आयन्ते ते देवा अब्रुवन् यान् पशून् उपाजीविष्मते अजीविष्म त इमे अन्वाग्मन्निति अन्वाग्मन्नित्यनु आग्मन् तेभ्य एतम् चतुर्दशरात्रम् प्रति चतुर्दशरात्रमिति चतुर्दशरात्रम् औहन्ते आदित्याः पृष्ठैः सुवर्गम् सुवर्गमिति सुवहागम् लोकमा आरोहन् त्र्यहाभ्यामस्मिन् त्र्यहाभ्यामिति त्रिअहाभ्याम् अस्मिल्लोके पशून् प्रति प्रत्यौहन् पृष्ठैः
पृष्ठैरादित्याः आदित्या अमुष्पिन् अमुष्पिल्लोके लोक आर्धुवन् त्र्यहाभ्यामस्मिन् त्र्यहाभ्यामिति अहाभ्याम् अस्मिन् लोके लोके पशवः पशवो ये एवं विद्वागुंसः विद्वागुंसश्चतुर्दशरात्रम् चतुर्दशरात्रमासते चतुर्दशरात्रमिति चतुर्दशरात्रम् आसत उभयोरेव लोकयोः लोकयोरुद्धवन्ति अस्मिग्श्च चामुष्मिन् अमुष्मिग्श्च च पृष्ठैरेव एवामुष्मिन् अमुष्मिल्लोके लोकरुद्धवन्ति त्र्यहाभ्यामस्मिन् त्र्यहाभ्यामिति अहाभ्याम् अस्मिन् लोके लोके ज्योतिः ज्योतिर्गौः गौरायुः आयुरिति इति त्र्यहो भवति त्र्यः इति अहः भवतीयम् इयम् वावज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षम् गौः गौरसौ असा वायुः आयुरिमानेव लोकानभ्यारोहन्ति यत् अभ्यारोहन्तीत्यभि आरोहन्ति यदन्यतः अन्यतः पृष्ठानि स्युर्विविधम् विविधज्ञ स्यात् विविधमिति विविधम् स्यान्मध्ये पृष्ठानि भवन्ति सविवधत्वायौजः सविवधत्वायेति सविवधत्वाय ओजो वै वीर्यम् पृष्ठान्योजः ओज एव वीर्यम् मध्यतो दधते बृहद्रसन्तराभ्यायन्ति बृहद्रसन्तराभ्यामिति बृहद्रसन्तराभ्याम् यन्तीयम् रसन्तरमसौ रसन्तरमिति रसन्तरम् असौ बृहदाभ्याम् आभ्यामेव यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव प्रतिष्ठन्ति एते वै यज्ञस्याञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुतिताभ्याम् श्रुति इति श्रुति ताभ्यामेव सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति पराञ्चो वै वा एते सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्तीत्यभि आरोहन्ति ये परासीनानि पृष्ठान्युपयन्ति उपयन्तीत्युपायन्ति त्रयहो भवति त्रयः इति त्रिअहः भवति प्रत्यवरोढ्या अथो प्रत्यवरोढ्या इति प्रति अवरोढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोः लोकयोर्ध्वोद् उत्तिष्ठन्ति चतुर्दशैताः चतुर्दशेति चतुर्दश एतास्तासां या दश दशाक्षरा
दशाक्षरा विराट दशाक्षरेति दशाक्षरा विराडन्नम् विराटिति विराट अन्नम् विराट विराट विराजाः विराटिति विराट विराजैव विराजेति विराजाः एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते याः याश्चतस्रः चतस्रश्चतस्रः चतस्रो दिशः दिशो दिक्षु दिक्ष्वेव एव प्रतितिष्ठन्ति तिष्ठन्ति रात्रौ अधिरात्रावभितः अधिरात्रावित्यति रात्रौ अभितो भवतः भवतः परिगृहीत्यै परिगृहीत्या इति परिगृहीत्यै इन्द्रो वै सदृङ् सदृङ् देवताभिः सदृङ् इति सदृङ् देवताभिरासीत् आसीत् सः स न व्यावृतम् व्यावृतमगच्छत् व्यावृतमिति वि आवृतम् अगच्छत् सः स प्रजापतिम् प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत् तस्मा एतम् पञ्चदशरात्रम् पञ्चदशरात्रमिति पञ्चदशरात्रम् प्रायच्छत् अयच्छत्तम् आहरतेन तेनायजत अयजत ततः ततो वै सः सोऽन्याभिः अन्याभिर्देवताभिः देवताभिर्व्यावृतम् व्यावृतमगच्छत् व्यावृतमिति वि आवृतम् अगच्छद्ये य एवम् विद्वागुंसः पञ्चदशरात्रमासते पञ्चदशरात्रमिति पञ्चदशरात्रम् आसते व्यावृतम् व्यावृतमेव व्यावृतमिति वि आवृतम् एव पाप्मना भ्रातृव्येण गच्छन्ति ज्योतिः ज्योतिर्गौः गौरायुः आयुरिति त्र्यहो भवति त्र्यः इति त्रिअहः भवतीयम् ज्योतिरन्तरिक्षम् गौः गौरसौ असावायुः आयुरेषु येष्वेव एव लोकेषु प्रतितिष्ठन्ति तिष्ठन्त्यसत्रम् असत्रम् वै वा एतद्यत् यदछन्दोमै यत् अछन्दोममित्यछन्दः मम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन सत्रम् देवता एव पृष्ठैरव अवरुन्धते रुन्धते पशून् छन्दोमैरोजः छन्दोमैरिति छन्दः मैः ओजो वै वीर्यम् पृष्ठानि पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये पशुषु प्रतितिष्ठन्ति पञ्चदशरात्रो भवति पञ्चदशरात्र इति पञ्चदशरात्रः भवति पञ्चदशो वज्रः पञ्चदश इति पञ्चदशः वज्रो वज्रमेव भ्रातृव्येभ्यः प्रहरन्ति हरन्ति रात्रौ अधिरात्रावभितः अधिरात्रावित्यति रात्रौ
अभितो भवतः भवत इन्द्रियस्य परिगृहीत्या इति परिगृहीत्यै इन्द्रो वै शिथिलः शिथिल इव प्रतिष्ठितः अप्रतिष्ठित आसीत् अप्रतिष्ठित इत्यप्रतिष्ठितः आसीत् सः ससुरेभ्यः असुरेभ्यो अभिभेत् सः स प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत् तस्मा एतम् 15 रात्रम् वज्रम् 15 रात्रमिति 15 रात्रम् वज्रम् प्रायच्छत् अयच्छत्तेन तेनासुरान् पराभाव्य विजित्य पराभाव्येति पराभाव्य विजित्य विजित्येति विजित्य श्रियमगच्छत् अग्निष्टुता पाप्मानम् अग्निष्टुतेत्यग्निस्तुता पाप्मानन्निः निरदहत अदहत 15 रात्रेण ऊजः 15 रात्रेणेति 15 रात्रेण बलमिन्द्रियम् वीर्यमात्मन्नधत्त अधत्त य एवम् विद्वागुंसः 15 रात्रमासते 15 रात्रमिति 15 रात्रम् आसते भ्रातृव्यानेव पराभाव्य विजित्य पराभाव्येति पराभाव्य विजित्य विजित्येति विजित्य श्रियम् गच्छन्त्यग्निष्टुता पाप्मानम् अग्निष्टुतेत्यग्निस्तुताः पाप्मानन्निः निर्दहन्ते 15 रात्रेण ऊजः 15 रात्रेणेति 15 रात्रेण ओजो बलमिन्द्रियम् वीर्यमात्मन्नधते एता एव पशव्याः 15 वै 15 वा अर्धमासस्य रात्रयः अर्धमासस्येत्यर्धमासस्य रात्रयोर्धमासशः अर्धमासशः संवत्सरः अर्धमासश इत्यर्धमासशः संवत्सर आप्यते संवत्सर इति संवत्सरः आप्यते संवत्सरम् पशवः संवत्सरमिति संवत्सरम् पशवो न प्रजायन्ते तस्मात् पशव्या एता एव सुवर्ग्याः 15 सुवर्ग्या इति सुवर्ग्याः 15 वै 15 अर्धमासस्य रात्रयः अर्धमासस्येत्यर्धमासस्य रात्रयोर्धमासशः अर्धमासशः संवत्सरः अर्धमासश इत्यर्धमासशः संवत्सर आप्यते संवत्सर इति संवत्सरः आप्यते संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवर्गः लोकस्तस्मात् सुवर्ग्याः ज्योतिः सुवर्ग्या इति सुवर्ग्याः ज्योतिर्गौः गौरायुः आयुरिति त्रयः भवति त्रयः इति त्रियः भवतीयम् इयम् वावज्योतिः ज्योतिरन्तरिक्षम् गौः गौरसौ असावायुः
आयुरिमान् इमानेव एव लोकान् लोकानभ्यारोहन्ति अभ्यारोहन्ति यत् अभ्यारोहन्तीत्यभि आरोहन्ति यदन्यतः अन्यतः पृष्ठानि पृष्ठानि स्युः स्युर्विविधम् विविधग्रस्यात् विविधमिति विविधम् स्यान्मध्ये मध्ये पृष्ठानि पृष्ठानि भवन्ति भवन्ति सविवधत्वाय सविवधत्वायौजः सविवधत्वायेति सविवधत्वाय ओजो वै वीर्यम् वीर्यम् पृष्ठानि पृष्ठान्योजः ओज एव वीर्यम् वीर्यम् मध्यतः मध्यतो दधते दधते बृहद्रसन्तराभ्याम् बृहद्रसन्तराभ्यायन्ति बृहद्रसन्तराभ्यामिति बृहत् रसन्तराभ्याम् यन्तीयम् इयम् वावरसन्तरम् रसन्तरमसौ रसन्तरमिति रसन्तरम् असौ बृहद् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव एव प्रतिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्याञ्जसायनी अञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुतीलाभ्याम् श्रुति श्रुति ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति यन्ति पराञ्चः पराञ्चो वै वा एते एते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति ये अभ्यारोहन्तीत्यभि आरोहन्ति ये पराचीनानि पराचीनानि पृष्ठानि पृष्ठान्युपयन्ति उपयन्ति प्रत्यङ् उपयन्तीत्युपयन्ति प्रत्यङ् त्र्यः त्र्यहो भवति त्र्यः इति त्रि अहः भवति प्रत्यवरोढ्यै प्रत्यवरोढ्या अथो प्रत्यवरोढ्या इति प्रति अवरोढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोः लोकयोः लोकयोरुद्ध्वा ऋद्ध्वोद् उत्तिष्ठन्ति तिष्ठन्ति पञ्चदश पञ्चदशैताः पञ्चदशेति पञ्चदश एतास्तासा तासायाः याः दशाक्षरा दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजाः विराडिति विराट् विराजैव विराजेति विराजाः एवान्नाद्ये अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते याः पञ्च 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 दिशः दिशो दिक्षु दिक्ष्वेव एव प्रतितिष्ठन्ति तिष्ठन्त्यति रात्रौ अधिरात्रावभितः अधिरात्राविद्यते रात्रौ अभितो भवतः भवत इन्द्रियस्य इन्द्रियस्य वीर्यस्य प्रजायै प्रजायै पशूनाम् प्रजाया इति प्रजायै पशूनाम् परिगृहीत्यै परिगृहीत्या इति परिगृहीत्यै प्रजापतिरकामयत प्रजापतिरिति प्रजापतिः अकामयतान्नादः अन्नादस्याम् अन्नाद इत्यन्नादः स्यामिति इति सः स एतकम् सप्तदशरात्रम् सप्तदशरात्रमपश्यते सप्तदशरात्रमिति सप्तदशरात्रम् अपश्यत्तम् तमा आहरत् अहरत्तेन
तेनायजत अयजत ततः ततो वै सः सोऽन्नादः अन्नादो भवते अन्नाद इत्यन्नादः अभवद्ये य एवं विद्वागुंसः विद्वागुंसः सप्तदशरात्रम् सप्तदशरात्रमासते सप्तदशरात्रमिति सप्तदशरात्रम् आसते अन्नादाः अन्नादा एव अन्नादा इत्यन्नादाः एव भवन्ति पञ्चाः पञ्चाहो भवति पञ्चाः इति पञ्चाः भवति पञ्च वै ऋतवः ऋतवः संवत्सरः संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतिष्ठन्ति अथो पञ्चाक्षरा अथो इत्यथोः पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्चाक्षरा पङ्क्तिः पाङ्क्तः पाङ्क्तो यज्ञः यज्ञो यज्ञमेव एवाव अवरुन्धते रुन्धते सत्रम् असत्रम् वै वा यदछन्दोमम् अछन्दोमं यत् अछन्दोममित्यछन्दः मम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः भवन्ति तेन सत्रम् देवताः देवता एव पृष्ठैरव अवरुन्धते रुन्धते पशून् छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दः मैः ओजो वै वीर्यम् पृष्ठानि पशवः पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये पशुषु तिष्ठन्ति सप्तदशरात्रो भवति सप्तदशरात्र इति सप्तदशरात्रः भवति सप्तदशः प्रजापतिः सप्तदश इति सप्तदशः प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्त्या अधिरात्रावभितः अधिरात्रावित्यधिरात्रौ अभितो भवतोऽन्नाद्यस्य परिगृहीत्यै अन्नाद्यस्येत्यन्नाद्यस्य परिगृहीत्या इति परिगृहीत्यै सा विराट् विराडिति विराट् विक्रम्यातिष्ठते विक्रम्येति विक्रम्य अधिष्ठत् ब्रह्मणा देवेष्वन्नेन अन्नेनासुरेषु ते देवा अकामयन्तोभयम् उभयगुंसम् संवृञ्जीमहि ब्रह्म च चान्नम् अन्नम् च चेति इति एता विगुंशतिगुम् रात्रिरपश्यन् ततो वै ते त उभयगुंसम् समवृञ्जत ब्रह्म च चान्नम् अन्नम् च ब्रह्मवर्चसिनः नादाः ब्रह्मवर्चसिन इति ब्रह्मवर्चसिनः अन्नादा भवन् अन्नादा इत्यन्नादाः भवन् ये एवम् विद्वागुंसः एता आसत उभयमेव संवृञ्जते ब्रह्म च चान्नम् अन्नम् च ब्रह्मवर्चसिनः
ब्रह्मवर्चसिनोन्नादाः ब्रह्मवर्चसिन इति ब्रह्म वर्चसिनः अन्नादा भवन्ति अन्नादा इत्यन्नादाः भवन्ति द्वे द्वे वै द्वे इति द्वे वा एते एते विराजौ एते इत्येते विराजौ तयोः विराजाविति विराजौ तयोरेव एव नाना प्रतिष्ठन्ति तिष्ठन्ति विगुंसः विगुंसो वै पुरुषः पुरुषो दशहस्त्याः हस्त्या अङ्गुलयः अङ्गुलयो दशपद्याः पद्यायावान् यावानेव एव पुरुषः पुरुषस्ताम् तमाप्त्वा आप्त्वोत् उत्तिष्ठन्ति तिष्ठन्ति ज्योतिः ज्योतिर्गौः गौरायुः आयुरिति त्र्यः भवन्ति त्र्यः इति त्रियः भवन्ति इयं वावरज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षं गौः गौरसो असा वायुः आयुरिमानेव एव लोकानभ्यारोहन्ति पूर्वम् अभ्यारोहन्तीत्यभिआरोहन्ति अभिपूर्वम् त्र्यः अभिपूर्वमित्यभिपूर्वम् त्र्यः भवन्ति त्र्यः इति त्रियः भवन्त्यभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभिपूर्वम् एव सुवर्गम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति यत् अभ्यारोहन्तीत्यभिआरोहन्ति यदन्यतः अन्यतः पृष्ठानि स्युर्विविधम् स्यात् विविधमिति विविधम् स्यान्मध्ये पृष्ठानि भवन्ति सविवधत्वायौजः सविवधत्वाय ओजो वै वीर्यम् पृष्ठान्योजः ओज एव वीर्यम् मध्यतो दधते बृहद्रसन्तराभ्यायन्ति बृहद्रसन्तराभ्यामिति बृहद्रसन्तराभ्याम् यन्तीय इयं वावरसन्तरम् रसन्तरमसौ रसन्तरमिति रसन्तरम् असौ बृहदाभ्यामेव एव यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव एव प्रतिष्ठन्ति एते वै इत्येते वै यज्ञस्याञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुति ताभ्यामेव सुवर्गमिति सुवहागम् लोकयन्ति परांशो वै वा एते सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति ये अभ्यारोहन्तीत्यभिआरोहन्ति ये पराचीनानि पृष्ठान्युपयन्ति उपयन्तीत्युपयन्ति त्रयः भवति त्रयः इति त्रियः भवति प्रत्यवरोढ्या अथो प्रत्यवरोढ्या इति प्रति अवरोढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोर्लोकयोः
लोकयोरुद्ध्वा रुद्भोज उत्तिष्ठन्ति तिष्ठन्ति रात्रौ अधिरात्रावभितः अधिरात्रावित्यधिरात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्यान्नाद्यस्य ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य अन्नाद्यस्य परिगृहीत्यै अन्नाद्यस्येत्यन्नाद्यस्य परिगृहीत्या इति परिगृहीत्यैः असावादित्यः आदित्योऽस्मिन् अस्मिल्लोके लोकासीत् आसीत्तम् तम् देवाः पृष्ठैः परिगृह्य सुवर्गम् परिगृह्येति परिगृह्य सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकमगमयन् अगमयन् अवस्थात् पर्यगृह्णन् अगृह्णन् दिवाकीर्त्येन सुवर्गे दिवाकीर्त्येन सुवर्गे लोके सुवर्गे इति सुभागे लोके प्रतिस्थापयन् अस्थापयन् परैः परस्तात् पर्यगृह्णन् अगृह्णन् पृष्ठैरुपावारोहन् उपावारोहन् इत्युपावारोहन् स वै वा असौ असावादित्यः आदित्योऽमुष्मिन् अमुष्मिल्लोके लोके परैरुभयतः उभयतः परिगृहीतो यत् परिगृहीत इति परिगृहीतः यत् पृष्ठानि भवन्ति सुवर्गमेव सुवर्गमिति सुवहागम् एव तैर्लोकम् यजमाना यन्ति परैरवस्थात् परिगृह्णन्ति दिवाकीर्त्येन सुवर्गे दिवाकीर्त्येनेति दिवाकीर्त्येन सुवर्गे लोके सुवर्गे इति सुवहागे लोके तिष्ठन्ति परैः परस्तात् परिगृह्णन्ति पृष्ठैरुपावरोहन्ति यत् उपावरोहन्तीत्युपावरोहन्ति यत्परे परस्तान्न न स्युः पराञ्चः सुवर्गाल्लोकात् सुवर्गादिति सुवहागात् लोकान्नि निष्पद्येरन् यदवस्थान्न न स्युः प्रजामिः प्रजादिति प्राजाः दहेयुरभितः अभितो दिवाकीर्त्यम् परः सामानः दिवाकीर्त्यमिति दिवाकीर्त्यम् परः सामानो भवन्ति परः सामान इति परः सामानः भवन्ति सुवर्गे एव सुवर्गे इति सुवहागे एवैनान् लोके उभयतः परिगृह्णन्ति यजमाना वै दिवाकीर्त्यम् संवत्सरः दिवाकीर्त्यमिति दिवाकीर्त्यम् संवत्सरः परः सामानः संवत्सर इति संवत्सरः परः सामानोऽभितः परः सामान इति परः सामानः अभितो दिवाकीर्त्यम् परः सामानः दिवाकीर्त्यमिति दिवाकीर्त्यम् परः सामानो भवन्ति परः सामान इति परः सामानः भवन्ति संवत्सर एव संवत्सर इति संवत्सरे एवोभयतः
ततः प्रति हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।